Hello friends. Today we are going to learn the sloka Shuklam Brahmam Vishnum. This is a sloka that is meant for Lord Ganesha. In this sloka, we invoke the deity Lord Ganesha to remove all our obstacles, both internal as well as external obstacles. Since Ganesha is the obstacle remover, he will help us in removing all the obstacles. What are some of the internal obstacles? The internal obstacles such as laziness, fear trauma anxiety stress are some of the internal obstacles now what are the external obstacles external obstacles can be anything for example a traffic jam it can also be discouragement in the form of a relative or it can also be distraction in the form of a friend all of these are external obstacles but the main obstacle is the internal obstacle so, before we start chanting this mantra, this sloka, it is better to know your target. It is good to know what you want to accomplish in life. And in accordance to that, ask the blessings, invoke Lord Ganesha, connect to Lord Ganesha, and ask for his help to remove your obstacles in accomplishing that specific target or goal. Now let us get into the meaning of this sloka. Shuklam Baradaram Vishnum means the one who is wearing white dress and is all pervading. Sashivaranam Shathur means the one who is shining like a moon and has four hands. Prasannavadanam, the one who is having a graceful face and a smiling face. Dhyayet means as we meditate Lord Ganesha in this form. That is, with white dhoti, all pervading, shining like a moon, with four hands and a beautiful face. Sarva vigno means all obstacles will be removed. Now, let us chant this mantra completely. Om shuklam baradaram Sashi Varanam chatur pujam prasannavadanam dhyayet. सर्वविघ्नोपशान्तये ॐ आई होप् यु वर् एबल् टु शान्त अलांग् विद् मी नाौ का लेरस् शान् द सेम् मन्त्र फोर् ट्वेण्टि वन् टैम्स् सो इट् इस् वेल् मेमोराइज ॐ शुक्लाम्बरदरं विष्णुं सशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं शतुर्पुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं सशिवर्णम् चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं सशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं शतुर्पुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं सशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं शतुर्पुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् ोपशान्तये ॐ ॐ शुक्लाम्बरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ नाव् बी स्टिल् बी अवेर् एन् अब्सोर्ब द ब्लेसिङ्ग्स् आफ़् लार्ड् गणेशा Let us practice stillness and silence for the next one minute. Now, let us give thanks to Lord Ganesha for all the blessings, the help, and for removing all our obstacles. Kindly continue practicing this loka before starting your day and before starting any important task. Thank you for watching. Kindly like, share, and subscribe if you like this video. Bye bye.